जय श्री कृष्ण, जय श्री राम, जय पंचमुखी हनुमान जी की। भक्तों, आने वाला पावन पर्व जन्माष्टमी केवल भगवान श्री कृष्ण के जन्म का दिन नहीं है, ये विजय का दिन है, जब धर्म ने अधर्म पर विजय पाई थी। आज मैं आपको सुनाने जा रहा हूँ पंचमुखी हनुमान जी का एक अद्वितीय विजय कवच मंत्र, जिसे जन्माष्टमी से पहले सुनना आपके जीवन में कृष्ण और हनुमान दोनों की अजेय शक्ति को आमंत्रित करना है। जी हाँ भक्तों, पंचमुखी हनुमान जी के 5 मुख, पूर्व में वानर मुख, दक्षिण में नरसिंह मुख, पश्चिम में गरुड़ मुख, उत्तर में वराह मुख और ऊपर हयग्रीव मुख पांचों दिशाओं से रक्षा करते हैं। और जब ये श्री कृष्ण की दिव्य कृपा से जुड़ते हैं तो आपके चारों ओर एक ऐसा अग्नि कवच बनता है जहां से कोई तंत्र, कोई शत्रु, कोई भी बुरी शक्ति पार नहीं हो सकती। इस मंत्र को आज से शुरू करें और जन्माष्टमी तक रोज 108 बार सुनें। विश्वास रखिए भक्तों, जन्माष्टमी के दिन आपका जीवन विजय, सुरक्षा और समृद्धि से भर जाएगा। ओम नमो भगवते पंचवदनाय, पूर्वमुखाय हनुमते, ताम्रवर्णाय महाबलाय, दक्षिणमुखाय नारसिंहाय करालवदनाय, पश्चिम मुखाय गरुड़ास्याय वज्रणखाय, उत्तरमुखाय आदिवराहाय शुक्लवर्णाय, ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय, ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय, पूर्वमुखाय हनुमते, ताम्रवर्णाय महाबलाय, दक्षिणमुखाय नारसिंहाय करालवदनाय, पश्चिम मुखाय गरुड़ास्याय वज्रणखाय, उत्तरमुखाय आदिवराहाय शुक्लवर्णाय, ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय, ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय, पूर्वमुखाय हनुमते, ताम्रवर्णाय महाबलाय, दक्षिणमुखाय नारसिंहाय करालवदनाय, पश्चिम मुखाय गरुड़ास्याय वज्रणखाय, उत्तरमुखाय आदिवराहाय शुक्लवर्णाय, ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय, ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय, पूर्वमुखाय हनुमते, ताम्रवर्णाय महाबलाय, दक्षिणमुखाय नारसिंहाय करालवदनाय, पश्चिम मुखाय गरुड़ास्याय वज्रणखाय, उत्तरमुखाय आदिवराहाय शुक्लवर्णाय, ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय, ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय, पूर्वमुखाय हनुमते, ताम्रवर्णाय महाबलाय, दक्षिणमुखाय नारसिंहाय करालवदनाय, पश्चिम मुखाय गरुड़ास्याय वज्रणखाय, उत्तरमुखाय आदिवराहाय शुक्लवर्णाय, ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय, ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय, पूर्वमुखाय हनुमते, ताम्रवर्णाय महाबलाय, दक्षिणमुखाय नारसिंहाय करालवदनाय, पश्चिम मुखाय गरुड़ास्याय वज्रणखाय, उत्तरमुखाय आदिवराहाय शुक्लवर्णाय, ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय, ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय, पूर्वमुखाय हनुमते, ताम्रवर्णाय महाबलाय, दक्षिणमुखाय नारसिंहाय करालवदनाय, पश्चिम मुखाय गरुड़ास्याय वज्रणखाय, उत्तरमुखाय आदिवराहाय शुक्लवर्णाय, ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय, ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय, पूर्वमुखाय हनुमते, ताम्रवर्णाय महाबलाय, दक्षिणमुखाय नारसिंहाय करालवदनाय, पश्चिम मुखाय गरुड़ास्याय वज्रणखाय, उत्तरमुखाय आदिवराहाय शुक्लवर्णाय, ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय, ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय, पूर्वमुखाय हनुमते, ताम्रवर्णाय महाबलाय, दक्षिणमुखाय नारसिंहाय करालवदनाय, पश्चिम मुखाय गरुड़ास्याय वज्रणखाय, उत्तरमुखाय आदिवराहाय शुक्लवर्णाय, ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय, ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय, पूर्वमुखाय हनुमते, ताम्रवर्णाय महाबलाय दक्षिण मुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तर मुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्व मुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्व मुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिण मुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तर मुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्व मुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्व मुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिण मुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तर मुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्व मुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्व मुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिण मुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तर मुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्व मुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्व मुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिण मुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तर मुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्व मुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्व मुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिण मुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तर मुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्व मुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्व मुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिण मुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तर मुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्व मुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्व मुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिण मुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तर मुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्व मुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्व मुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिण मुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तर मुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्व मुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्व मुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिण मुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तर मुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्व मुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्व मुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिण मुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तर मुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्व मुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्व मुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिण मुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तर मुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय। सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते। ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय। सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते। ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय। सूर्यकोटि संप्रभाय। ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय। पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय। दक्षिणमुखाय नारसिंहाय करालवदनाय। पश्चिम मुखाय गरुड़ास्याय वज्रणखाय। उत्तरमुखाय आदिवराहाय शुक्लवर्णाय। ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय। ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय। पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय। दक्षिणमुखाय नारसिंहाय करालवदनाय। पश्चिम मुखाय गरुड़ास्याय वज्रणखाय। उत्तरमुखाय आदिवराहाय शुक्लवर्णाय। ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय। ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय। पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय। दक्षिणमुखाय नारसिंहाय करालवदनाय। पश्चिम मुखाय गरुड़ास्याय वज्रणखाय। उत्तरमुखाय आदिवराहाय शुक्लवर्णाय। ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय। ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय। पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय। दक्षिणमुखाय नारसिंहाय करालवदनाय। पश्चिम मुखाय गरुड़ास्याय वज्रणखाय। उत्तरमुखाय आदिवराहाय शुक्लवर्णाय। ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय। ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय। पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय। दक्षिणमुखाय नारसिंहाय करालवदनाय। पश्चिम मुखाय गरुड़ास्याय वज्रणखाय। उत्तरमुखाय आदिवराहाय शुक्लवर्णाय। ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय। ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय। पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय। दक्षिणमुखाय नारसिंहाय करालवदनाय। पश्चिम मुखाय गरुड़ास्याय वज्रणखाय। उत्तरमुखाय आदिवराहाय शुक्लवर्णाय। ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय। ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय। पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय। दक्षिणमुखाय नारसिंहाय करालवदनाय। पश्चिम मुखाय गरुड़ास्याय वज्रणखाय। उत्तरमुखाय आदिवराहाय शुक्लवर्णाय। ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय। ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय। पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय। दक्षिणमुखाय नारसिंहाय करालवदनाय। पश्चिम मुखाय गरुड़ास्याय वज्रणखाय। उत्तरमुखाय आदिवराहाय शुक्लवर्णाय। ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय। ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय। पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय। दक्षिणमुखाय नारसिंहाय करालवदनाय। पश्चिम मुखाय गरुड़ास्याय वज्रणखाय। उत्तरमुखाय आदिवराहाय शुक्लवर्णाय। ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय। ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय। पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय। दक्षिणमुखाय नारसिंहाय करालवदनाय। पश्चिम मुखाय गरुड़ास्याय वज्रणखाय। उत्तरमुखाय आदिवराहाय शुक्लवर्णाय। ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय। ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय। पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय। दक्षिणमुखाय नारसिंहाय करालवदनाय। पश्चिम मुखाय गरुड़ास्याय वज्रणखाय। उत्तरमुखाय आदिवराहाय शुक्लवर्णाय। ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय। ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय। पूर्वमुखाय हनुमते। ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय। सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटिसंप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते। ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्। ओम नमो भगवते पंचवदनाय पूर्वमुखाय हनुमते ताम्रवर्णाय महाबलाय दक्षिणमुखाय नारसिंहाय करालवदनाय पश्चिम मुखाय गरुड़ास्याय वज्रणखाय उत्तरमुखाय आदिवराहाय शुक्लवर्णाय ऊर्ध्वमुखाय हयग्रीवाय सूर्यकोटि संप्रभाय ओम पंचवदनाय विद्महे महाबलाय धीमहि तन्नो हनुमानः प्रचोदयात्।